शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च यौ समोभ्यां दूपदिशः सौत्राकपालुकाम् अकल्पयन्नः विदित्यं वीदिशामि ॐ श्रीश्चरे लक्ष्मीश्च प्रज्ञाबहु रात्रै पार्श्वे नक्षत्राणि रूपांश्लोक्यात्तम् कृष्णन्यगाणामम् ऐगाणसवलोकम् ऐगाणः जगृहीरजगमय जन्तादैवास्थानि सर्वाणि प्रथमान्यासन्नो देहनाकं महिमानः सजन्तन्द्रपूर्वे साध्याः सन्ति देवाः सर्वपुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् यस्याङ्के च विभाति भूधरसुधा देवापगा मस्तके बाले बालविदुर्गले जगरं यस्योरसि व्यालरात् सोऽयं